श्री काशीविश्वनाथस्तोत्रं गङ्गातरङ्गरमणीयजटकलापं गौरीनिरन्तरविभूषित वामभागं नारायणप्रियमनङ्गमदापारं वाराणसी पुरपतिं भज विश्वनाथ वाचामगोचरमनेकगुणस्वरूपं वागीशविष्णुसुरसेवितपदपीठं वामेन विग्रहरेण कलत्रवन्तं वाराणसीपुरपतिं भज विश्वनाथं भुजगभूषण ोषिताङ्गं व्याघ्राजिनां वरधरं जटिलं त्रिनेत्रं पाशाङ्कुशभयवरप्रदशूलपाणिं वाराणसी पुरपतिं भज विश्वनाथं बालेक्षणानलविशोषितपञ्चबाणम् नागानिपारचितबासुरकर्णपूरम् वाराणसी पुरपतिं भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजानाम् नागान्तकं धनुजपुङ्गमपन्नगानां दावानलं मरणचोकजराटवीनां वाराणसीपुरपतिं पुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयं नागात्मकं सकलनिष्कळमात्मरूपं वाराणशीपुरपतिं भज विश्वनाथ आशां विहाय परिवृत्य परस्य निन्दां आपीरतिं सुनिवार्य मनःसमाधौ आदाय वृत्कमलमध्यगतं परेशं वाराणशीपुरपतिं भज विश्वनातुं रागादिदोषरहितं स्वजनानुरागम् वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यदैयसुभगं गरलाभिरामं वाराणशी पुरपतिं भज विश्वनाथम् वाराणशी पुरपते स्तवनं शिव स्या अष्टकमिदम् पठते मनुष्या विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं संप्राप्य देवनिलये लभते च मोक्षं संप्राप्य देवनिलये लभते च मोक्षम् विश्वनाथाष्टकमिदं पुण्यम् य पठे शिवलोकमवाप्नोति शिवेन सह मोदते